न मे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन। नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि। न मे पार्थ अस्ति कर्तव्यं त्रिषु लोकेषु किञ्चन। न अनवाप्तम् अवाप्तव्यं वर्ते एव च कर्मणि। न मे पार्थास्ति कर्तव्यम्। न मे पार्थास्ति कर्तव्यम्। त्रिषु लोकेषु किञ्चन। त्रिषु लोकेषु किञ्चन। नानवाप्तमवाप्तव्यम्। नानवाप्तमवाप्तव्यम्। वर्त एव च कर्मणि। वर्त एव च कर्मणि। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन। नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि। नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन। नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन।